श्री महामृत्युंजय स्तोत्र। ओम अस्य श्री महामृत्युंजय स्तोत्र मंत्रस्य श्री मार्कंडेय ऋषिः अनुष्टुप छंदः। श्री मृत्युंजयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्युशान्त्यर्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। चंद्रार्काग्निविलोचनं स्मितमुखं पदमद्वयान्तस्थितं मुद्रापाशमृगाक्ष्य सत्रविलसत्पाणिं हिमांशुप्रभं कोटीन्दु प्रगलत् सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावये। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्ष्यं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धोलित सर्वांगं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शंकरं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरारोगैः पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहाकालस्तोत्रम्। दृष्ट्वा देवं महाकालं कालिकांगं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत् सुरपूजिते। भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्य
करं महाकालमनन्तमीडे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे विनयनमायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियनमायाद्यधीशाय धीविचित्राय शम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे करालकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे च महाकालाय ते नमः। नमो उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः। परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृतपद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। श्रीमहादेवस्तोत्रम् प्रजापतय ऊचुः देवदेव महादेव भूतात्मन भूतभावन त्राहि नः शरणापन्नास्त्रैलोक्यदहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः त्वं त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो तत्से यदा स्वदृग्भूमन् ब्रह्म विष्णु शिवाभिधां त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनः नानाशक्तिभिराभातस्त्वमात्मा जगदीश्वरः त्वं शब्दयोनिर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्म स्त्वयक्षरं तत्त्रिवृदामनन्ति अग्निर्मुखं तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजं कालं गतिं तेऽखिलदेवतात्मनो दिशश्च कर्णौ रसनं जलेशयं नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुषि जलं स्मरेतः परावरात्मा श्रयणं त्वमात्मा सोमो नमोऽद्योर्भगवन् शिरस्ते कुक्षिः समुद्रा गिर्योऽस्थिसङ्घा रोमाणि सर्वौषधिविरुधस्ते छन्दांसि साक्षात् तव सप्तधातव स्त्रयीमयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेष यस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थिस्तिस्ते छायात्वधर्मोर्मिषुयैर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साङ्ख्यात्मनः शास्त्रकृतस्तवेक्ष्या छन्दोमयो देवऋषिः पुराणः न ते गिरित्राखिललोकपाल विरिञ्चि वैकुण्ठसुरेन्द्रगम्यं ज्योतिः परं यत्र रजस्तमश्च सत्त्वं न यद् ब्रह्म निरस्तभेदं कामाध्वरत्रिपुरकालगराद्यनेक भूतद्रुहः शपतयः स्तूयते न तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्र वह्निस्फुलिङ्गशिखया भसितं न वेद ये त्वात्मराम गुरुभिर्हृदि चिन्तिताङ्घ्रि
द्वन्द्वं चरन्तमु मया तपसाभितप्तं कथन्त्र उरगपुरुषं निरतं श्मशाने तेनो नमोतिमविदंस्तव हातलञ्जाः तत्तस्य ते सदसतोः परतः परस्य नाञ्जः स्वरूपगमने प्रभवन्ति भ्रूमः ब्रह्मादयः किमुत संस्तमने वयं तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत् परं पश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते व्यक्तकर्मणः। ॐ अस्य श्रीमहामृत्युञ्जय स्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्ष्य सत्रविलसत्पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत् सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावये। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्ष्यं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धोलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरारोगे पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत्
नमः शिवाय सांबाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहाकालस्तोत्रम्। दृष्ट्वा देवं महाकालं कालिकांगं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते। भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्य करं महाकालमनन्तमीडे। नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे विनयनमायास्वरूपाय भैरवाय नमोऽस्तुते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियनमायाद्यधीशाय धीविचित्राय शम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे करालकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे च महाकालाय ते नमः। नमो उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः। परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृतपद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्यक्षाय च त्रिमूर्तये। श्रीमहादेवस्तोत्रम्। प्रजापतय ऊचुः देवदेव महादेव भूतात्मन भूतभावन त्राहि नः शरणापन्नास्त्रैलोक्यदहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः त्वं त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो तत्से यदा स्वदृग्भूमन् ब्रह्म विष्णु शिवाभिधां त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनः नानाशक्तिभिराभात त्वमात्मा जगदीश्वरः त्वं शब्दयोनिर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्म स्वस्यक्षरं तत्त्रिवृदामनन्ति अग्निर्मुखं तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजं कालं गतिं तेऽखिलदेवतात्मनो दिशश्च कर्णौ रसनं जलेशयं नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुषि जलं स्मरेतः परावरात्मा श्रयणं त्वमात्मा सोमो नमोऽद्योर्भगवन् शिरस्ते कुक्षिः समुद्रा गिर्योऽस्थिसङ्घा रोमाणि सर्वौषधिविरुधस्ते छन्दांसि साक्षात् तव सप्तधातव स्त्रयीमयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेष यस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थिस्तिस्ते छायात्वधर्मोर्मिषुयैर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साङ्ख्यात्मनः शास्त्रकृतस्तवेक्ष्या
छन्दोमयो देवर्षिः पुराणः न ते गिरित्राखिललोकपाल विरिञ्चि वैकुण्ठसुरेन्द्रगम्यं ज्योतिः परं यत्र रजस्तमश्च सत्त्वं न यद् ब्रह्म निरस्तभेदं कामाध्वरत्रिपुरकालगराद्यनेक भूतद्रुहः शपतयः स्तूयते न तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्र वह्निस्फुलिङ्ग शिखया भसितं न वेद ये त्वात्मराम गुरुभिर्हृदि चिन्तिताङ्घ्रि द्वन्द्वं चरन्तमुमया तपसाभितप्तं कथन्त्र उर्गपुरुषं निरतं श्मशाने तेनो नमोतिमविदंस्तव हातलञ्जाः तत्तस्य ते सदसतोः परतः परस्य नाञ्जः स्वरूपगमने प्रभवन्ति भ्रूमः ब्रह्मादयः किमुत संस्तमने वयं तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत् परं पश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते व्यक्तकर्मणः। ॐ अस्य श्री महामृत्युञ्जय स्तोत्र मंत्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्युशान्त्यर्थं सकलैश्वर्य प्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्ष्य सत्रविलसत्पाणिं हिमांशुप्रभं कोटीन्दूप्रगलत् सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावये। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्ष्यं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धोलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति। शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
मार्कण्डेय कृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्यो भयं नास्ति नाग्निचौर भयं क्वचित् शतावर्तं प्रकर्तव्यं संकटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरा रोगे पीडितं कर्म बन्धने तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीमहाकालस्तोत्रम् दृष्ट्वा देवं महाकालं कालिकांगं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत् सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्य करं महाकालमनन्तमीडे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः। नमः परमरूपाय परमार्थैकरूपिणे विनयनमायास्वरूपाय भैरवाय नमोऽस्तु ते। ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियनमायाद्यधीशाय धीविचित्राय शम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे करालकाष्ठादिरूपाय पराय शम्भवे नमः। ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे च महाकालाय ते नमः। नमो उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृतपद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः। धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः। गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः। त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्र्यक्षाय च त्रिमूर्तये। श्रीमहादेवस्तोत्रम् प्रजापतय ऊचुः देवदेव महादेव भूतात्मन भूतभावन त्राहि नः शरणापन्नास्त्रैलोक्यदहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः त्वं त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो तत्से यदा स्वदृग्भूमन् ब्रह्म विष्णु शिवाभिधां त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनः नानाशक्तिभिराभातस्त्वमात्मा जगदीश्वरः त्वं शब्दयोनिर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्म स्त्वयक्षरं तत्त्रिवृदामनन्ति अग्निर्मुखं तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजं कालं गतिं तेऽखिलदेवतात्मनो दिशश्च कर्णौ रसनं जलेशयं नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुंसि जलं स्मरेतः परावरात्मा श्रयणं त्वमात्मा
सोमो नमोऽद्योर्भगवन् शिरस्ते कुक्षिः समुद्रा गिर्योऽस्थि सङ्घा रोमाणि सर्वौषधिविरुधस्ते छन्दांसि साक्षात् तव सप्तधातव स्त्रयीमयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेष यस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थिस्तिस्ते छायात्वधर्मोर्मिषुयेर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साङ्ख्यात्मनः शास्त्रकृतस्तवेक्ष्या छन्दोमयो देवर्षिः पुराणः न ते गिरित्राखिललोकपाल विरिञ्चि वैकुण्ठसुरेन्द्रगम्यं ज्योतिः परं यत्र रजस्तमश्च सत्त्वं न यद् ब्रह्म निरस्तभेदं कामाध्वरत्रिपुरकालगराद्यनेक भूतद्रुहः शपतयः स्तूयते न तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्र वह्निस्फुलिङ्ग शिखया भसितं न वेद ये त्वात्मराम गुरुभिर्हृदि चिन्तिताङ्घ्रि द्वन्द्वं चरन्तमुमया तपसाभितप्तं कथन्त्र उर्गपुरुषं निरतं श्मशाने तेनो नमोतिमविदंस्तव हातलञ्जाः तत्तस्य ते सदसतोः परतः परस्य नाञ्जः स्वरूपगमने प्रभवन्ति भ्रूमः ब्रह्मादयः किमुत संस्तमने वयं तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत् परं पश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते व्यक्तकर्मणः। ॐ अस्य श्रीमहामृत्युञ्जय स्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्ष्य सत्रविलसत्पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत् सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावये। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्ष्यं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धोलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरारोगे पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः श्रीमहाकालस्तोत्रम् दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत् सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्य करं महाकालमनन्तमीडे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे विनयनमायास्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियनमायाद्यधीशाय धीविचित्राय शम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे करालकाष्ठादिरूपाय पराय शम्भवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे च महाकालाय ते नमः नमो उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृतपद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्यक्षाय च त्रिमूर्तये श्रीमहादेवस्तोत्रम् प्रजापतय ऊचुः देवदेव महादेव भूतात्मन भूतभावन त्राहि नः शरणापन्नास्त्रैलोक्यदहनाद्विषात् त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः त्वमर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो तत्से यदा स्वदृग्भूमन् ब्रह्म विष्णु शिवाभिधां त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनः नानाशक्तिभिराभात त्वमात्मा जगदीश्वरः त्वं शब्दयोनिर्जगदादिरात्मा
प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्म स्वस्यक्षरं तत्त्रिवृदामनन्ति अग्निर्मुखं तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजं कालं गतिं तेऽखिलदेवतात्मनो दिशश्च कर्णौ रसनं जलेशयम् नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुंसि जलं स्मरेतः परावरात्मा श्रयणं त्वमात्मा सोमो नमोऽद्योर्भगवन् शिरस्ते कुक्षिः समुद्रा गिर्योऽस्थिसङ्घा रोमाणि सर्वौषधिविरुधस्ते छन्दांसि साक्षात् तव सप्तधातव स्त्रयीमयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेष यस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थिस्तिस्ते छायात्वधर्मोर्मिषुयेर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साङ्ख्यात्मनः शास्त्रकृतस्तवेक्ष्या छन्दोमयो देवर्षिः पुराणः न ते गिरित्राखिललोकपाल विरिञ्चि वैकुण्ठसुरेन्द्रगम्यं ज्योतिः परं यत्र रजस्तमश्च सत्त्वं न यद् ब्रह्म निरस्तभेदं कामाध्वरत्रिपुरकालगराद्यनेक भूतद्रुहः शपतयः स्तूयते न तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्र वह्निस्फुलिङ्गशिखया भसितं न वेद ये त्वात्मराम गुरुभिर्हृदि चिन्तिताङ्घ्रि द्वन्द्वं चरन्तमुमया तपसाभितप्तं कथन्त्र उरगपुरुषं निरतं श्मशाने तेनो नमोतिमविदंस्तव हातलञ्जाः तत्तस्य ते सदसतोः परतः परस्य नाञ्जः स्वरूपगमने प्रभवन्ति भ्रूमः ब्रह्मादयः किमुत संस्तमने वयं तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत् परं पश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते व्यक्तकर्मणः। ॐ अस्य श्रीमहामृत्युञ्जय स्तोत्रमन्त्रस्य श्रीमार्कण्डेय ऋषिः अनुष्टुप् छन्दः श्रीमृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्टसमस्तमृत्युशान्त्यर्थं सकलैश्वर्यप्राप्त्यर्थं जपे विनियोगः। चन्द्रार्काग्निविलोचनं स्मितमुखं पद्मद्वयान्तस्थितं मुद्रापाशमृगाक्ष्य सत्रविलसत्पाणिं हिमांशुप्रभं कोटीन्दुप्रगलत् सुधाप्लुततमुं हारादिभूषोज्ज्वलं कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावये। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्ष्यं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्र्यक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोद्धोलित सर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तं अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गंगाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यं यावदायुररोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति शिवेशानां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति मार्कण्डेयकृतं स्तोत्रं यः पठेच्छिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयं क्वचित् शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकं मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्म मृत्यु जरारोगे पीडितं कर्मबन्धने तावकस्त्वद्गतः प्राणस्त्वच्चित्तोऽहं सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाख्यमनुं जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः श्रीमहाकालस्तोत्रम् दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत् सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्य करं महाकालमनन्तमीडे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे विनयनमायास्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियनमायाद्यधीशाय धीविचित्राय शम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे करालकाष्ठादिरूपाय पराय शम्भवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे च महाकालाय ते नमः नमो उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृतपद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय शम्भवे विभवे नमः धियां प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय यतिसूक्ष्माय ते नमः त्रिगुणाय त्र्यधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यं त्यक्षाय च त्रिमूर्तये श्रीमहादेवस्तोत्रम् प्रजापतय ऊचुः देवदेव महादेव भूतात्मन भूतभावन त्राहि नः शरणापन्नास्त्रैलोक्यदहनाद्विषात्
त्वमेकः सर्वजगत ईश्वरो बन्धमोक्षयोः त्वं त्वामर्चन्ति कुशलाः प्रपन्नार्तिहरं गुरुं गुणमय्या स्वशक्त्यास्य सर्गस्थित्यप्ययान् विभो तत्से यदा स्वदृग्भूमन् ब्रह्म विष्णु शिवाभिधां त्वं ब्रह्म परमं गुह्यं सदसद्भावभावनः नानाशक्तिभिराभातस्त्वमात्मा जगदीश्वरः त्वं शब्दयोनिर्जगदादिरात्मा प्राणेन्द्रियद्रव्यगुणस्वभावः कालः क्रतुः सत्यमृतं च धर्म स्त्वयक्षरं तत्त्रिवृदामनन्ति अग्निर्मुखं तेऽखिलदेवतात्मा क्षितिं विदुर्लोकभवाङ्घ्रिपङ्कजं कालं गतिं तेऽखिलदेवतात्मनो दिशश्च कर्णौ रसनं जलेशयं नाभिर्नभस्ते श्वसनं नभस्वान् सूर्यश्च चक्षुषि जलं स्मरेतः परावरात्मा श्रयणं त्वमात्मा सोमो नमोऽद्योर्भगवन् शिरस्ते कुक्षिः समुद्रा गिर्योऽस्थिसङ्घा रोमाणि सर्वौषधिविरुधस्ते छन्दांसि साक्षात् तव सप्तधातव स्त्रयीमयात्मन् हृदयं सर्वधर्मः मुखानि पञ्चोपनिषदस्तवेष यस्त्रिंशदष्टोत्तरमन्त्रवर्गः यत्तच्छिवाख्यं परमार्थतत्त्वं देवस्वयं ज्योतिरवस्थिस्तिस्ते छायात्वधर्मोर्मिषुयैर्विसर्गो नेत्रत्रयं सत्त्वरजस्तमांसि साङ्ख्यात्मनः शास्त्रकृतस्तवेक्ष्या छन्दोमयो देवर्षिः पुराणः न ते गिरित्राखिललोकपाल विरिञ्चि वैकुण्ठसुरेन्द्रगम्यं ज्योतिः परं यत्र रजस्तमश्च सत्त्वं न यद् ब्रह्म निरस्तभेदं कामाध्वरत्रिपुरकालगराद्यनेक भूतद्रुहः शपतयः स्तूयते न तत्ते यस्त्वन्तकाल इदमात्मकृतं स्वनेत्र वह्निस्फुलिङ्गशिखया भसितं न वेद ये त्वात्मरामगुरुभिर्हृदि चिन्तिताङ्घ्रि द्वन्द्वं चरन्तमुमया तपसाभितप्तं कथन्त्र उर्गपुरुषं निरतं श्मशाने तेनो नमोतिमविदंस्तव हातलञ्जाः तत्तस्य ते सदसतोः परतः परस्य नाञ्जः स्वरूपगमने प्रभवन्ति भ्रूमः ब्रह्मादयः किमुत संस्तमने वयं तु तत्सर्गसर्गविषया अपि शक्तिमात्रम् एतत् परं पश्यामो न परं ते महेश्वर मृडनाय हि लोकस्य व्यक्तिस्ते व्यक्तकर्मणः।